वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे अद्य अस्ति चतुश्चत्वारिंशत्तमं सत्रम्। पृष्ठसङ्ख्या अस्ति 63 पृष्ठम्। प्रथमं वाक्यं परिशीलयामः। अस्ति तेन बहवः सम्पर्कितव्याः सन्ति। कार्यकर्तृभिः कस्यचित् कार्यक्रमस्य निर्णयः क्रियते। तस्मिन् कार्यक्रमे बहवः आगच्छेयुः इति अपेक्षा अस्ति। बहूनां सम्पर्कः करणीयः अस्ति। वयं जानीमः एव, कार्यकर्तारः जनानां सम्पर्कं कुर्मः। बहूनां सम्पर्कः करणीयः अस्ति। कश्चन जनः अस्ति, तेन बहवः सम्पर्कितव्याः भवन्ति। बहूनां सम्पर्कः करणीयः भवति इत्यर्थे एतद्वाक्यं प्रयुक्तं भवति। किन्तु सम्पर्कितव्याः इति न वक्तव्यम्। सम्पर्चितव्याः इति, सम्पर्कयितव्याः इति, सम्पर्कणीयाः इति वा प्रयोक्तव्यम्। किञ्चित् अवधानपूर्वकं श्रोतव्यं भवति। अतः बहवः एतद्विषये प्रमादं कुर्मः वयम्। मया सः जनः सम्पर्कितव्यः अस्ति इत्येवं वदामः। सम्पर्कितव्यः इति न वक्तव्यं, सम्पर्चितव्यः, सम्पर्चितव्यः इति वा। सम्पर्कशब्दमेव वक्तुम् इच्छामः चेत् सम्पर्कयितव्यः इति वा, सम्पर्कणीयः इति वा प्रयोगः करणीयः। किमर्थम् इति चेत् अत्र धातुः अस्ति पृची सम्पर्के इति धातुः। पृची धातोः तव्यदन्तं रूपं प्रयोक्तुम् इच्छति प्रयोक्ता। पृच धातुः तव्यप्रत्ययः इति स्थिते इडागमे पृची धातुः इडागमः भवति। पर्चितव्यम् इति रूपं भवति। सम् इति उपसर्गः, सम्पर्चितव्यम् इति रूपं भवति। तत्र चकारस्य कुत्वम् इत्युक्ते सम्पर्चितव्यं चकारः यदस्ति तस्य कुत्वम् उक्त्वा सम्पर्कितव्यम् इति वक्तुम् इच्छामः। किन्तु चकारस्य कुत्वं नाम ककारः दुर्लभः। चकारस्य कुत्वं दुर्लभम्। चकारः कुत्वं प्राप्तुं नार्हति। अतः सम्पर्चितव्यः इत्येव वक्तव्यं भवति। तर्हि सम्पर्कयति, सम्पर्कयितव्यम् इति कथं सिद्धम् इति प्रश्नः क्रियते चेत्, सम्पर्कयति इत्यस्मात् सम्पर्कशब्दात् तत्करोति तदाचष्टे इति निचि सम्पर्कयति इति रूपम्। तस्मात् सम्पर्कयति इत्यस्मात् तव्यत् प्रत्यये कृते सति तव्यति सम्पर्कयितव्यम् इति रूपं सिद्धं भवति। अत्र ककारश्रवणं तु भवति। सम्पर्कयितव्यम् ककारस्य श्रवणम् अत्र भवति। सम्पर्चितव्यम् इत्यत्र ककारस्य श्रवणं नास्ति। अत्र ककारस्य श्रवणं तु भवति, किन्तु
नेः लोपस्य अभावात् संपर्कयितव्यम् इति रूपं भवति। संपर्कितव्यम् इति न भवति, संपर्कयितव्यम् इति रूपम्। तन्नाम इकारश्रवणं ककारोत्तरं न अपितु यकारोत्तरं। संपर्की इति ककारोत्तरम् इकारस्य श्रवणं न, संपर्कयितव्यं यकारोत्तरम् इकारस्य श्रवणं भवति। अनन्तरं संपर्कणीयम् इति कथं सिद्धम् इति चेत् संपर्कयति इत्यस्मात् अनीयर् प्रत्यये कृते सति अनीयरि संपर्कणीयम् इति रूपम्। संपर्कयितव्यं संपर्कणीयम् इति। पृची धातोः अनीयरि पर्चनीयम् इति रूपम्। संपर्चनीयम् साक्षात् पृची धातोः एव अनीयर् प्रत्ययः क्रियते चेत् पर्चनीयं संपर्चनीयम्। किन्तु संपर्कयति इति प्रथमं साधयित्वा तस्य णिच् तस्य अनीयर् प्रत्ययं कुर्मः चेत् संपर्कणीयम् इति रूपं साधयितुं शक्यम्। आहत्य एषः पृची धातुः किञ्चित् कष्टं ददाति, क्लेशं जनयति। अतः ग्रन्थकारः अग्रे पृची धातोः साक्षात् लट्लकारे रूपं भवति, पृणक्ति इति रूपं भवति। केवलः धातुः अस्ति चेत्, पृची धातुः अस्ति चेत् लट्लकारे रूपं भवति पृणक्ति। सम् उपसर्गः अस्ति चेत् संपृणक्ति। कश्चन कार्यकर्ता अन्यस्य कस्यचित् संपर्कं करोति। संपर्कं करोति इति एकेन शब्देन वक्तुम् इच्छति चेत् कथं वक्तव्यं? संपृणक्ति इति वक्तव्यम्। गोविन्दः शङ्करं संपृणक्ति इति वक्तव्यं भवति। अतः पृची धातोः पृणक्ति इत्यस्य कृद्रूपाणि, संपर्कयति इत्यस्य कृद्रूपाणि च अधः दीयन्ते वैशद्याय, विशदता निमित्तं स्पष्टता निमित्तं कानिचित् रूपाणि अत्र दत्तानि सन्ति। सर्वत्र पृची धातोः, तत्र आरम्भे दत्तमस्ति पृची धातोः इति, अनन्तरम् अस्ति संपर्कयतेः इति। इत्युक्ते प्रथमं यद्दत्तमस्ति तत् पृणक्तेः, यस्य लट्लकारे पृणक्ति इति रूपं भवति तस्य रूपाणि। अनन्तरं तस्य एव अनन्तरं निजन्तं कृत्वा तत्करोति तदा चष्टे इति संपर्कयति इति प्रथमं साधयित्वा अनन्तरं तस्य रूपाणि अन्ते दत्तानि सन्ति। अतः संपर्कयतेः रूपाणि अन्तिमस्तम्भे दत्तानि। मध्यमस्तम्भे पृची धातोः पृणक्तेः रूपाणि दत्तानि सन्ति। प्रथमं तु कः प्रत्ययः इति दर्शितमस्ति। तव्यत् प्रत्यये कृते सति पृची धातोः पर्चितव्यम् इति रूपं भवति। सम् इति उपसर्गः योजितः अस्ति, अतः संपर्चितव्यम्। संपर्कयति इत्यस्य तव्यत् प्रत्यये सति संपर्कयितव्यम् इति रूपम्। अनीयर् प्रत्यये कृते सम् उपसर्गपूर्वकस्य पृची धातोः रूपं भवति संपर्चनीयम्। संपर्कयतेः रूपं भवति संपर्कणीयम्। क्त्वा प्रत्ययः कृतः चेत् पृची धातोः रूपं भवति पृक्तः, सम् इति उपसर्गः अस्ति संपृक्तः। तथैव
संपर्कयतेः क्त्वा प्रत्ययः क्रियते चेत् तत्र तु भवति संपर्कितः, तत्र तु क्त्वा न भवति, सम्मिति उपसर्गः अस्ति, तदा तु संपर्क्य इति वक्तव्यं भवति। अत्र तु संपर्कितः इति दत्तमस्ति, संपर्क्य इति वक्तव्यं भवति। शत्रुप्रत्यये सति पुल्लिङ्गे पृणक्तेः इत्युक्ते पृची धातोः सम् उपसर्गः अस्ति, संपृञ्चन् इति रूपं भवति। कार्यकर्ता अन्यं संपृञ्चन् अस्ति, अथवा संपर्कयतेः संपर्कयन् अस्ति इति रूपं भवति। स्त्रीलिङ्गे संपृचन्ति संपृञ्चन्ति संपृञ्चन्ति इति रूपं भवति। संपर्कयतेः रूपं भवति संपर्कयन्ति इति भवति। तुमुन् प्रत्यये कृते सति केवलस्य धातोः चेत् पर्चितुं समुपसर्गः संपर्चितुं, संपर्कयतेः रूपं तु भवति संपर्कयितुं। ल्यप् प्रत्यये सति संपृच्य संपर्क्य, संपृच्य संपर्क्य। तर्हि उपरि संपृक्तः संपर्कितः इत्यस्ति, तत्र मुद्रणदोषः अस्ति। संपृक्तः संपर्कितः उभयत्रापि क्तप्रत्ययः इति भवेत्। क्त्वा न क्तप्रत्ययः, संपृक्तः इत्यत्र क्तप्रत्ययः, संपर्कितः इत्यत्रापि क्तप्रत्ययः, तत्र क्त्वा इति मुद्रणदोषः। ल्यप् प्रत्यये कृते सति संपृच्य संपर्कयतेः संपर्क्य इति रूपम्। ल्युट् प्रत्यये कृते, अत्रापि लेट् इत्यस्ति, ल्युट् प्रत्यये कृते संपर्चनं, प्रणक्तेः चेत् संपर्चनम् इति रूपम्। अनन्तरं संपर्कयतेः चेत् संपर्कणम् इति रूपं भवति। एवं रूपेषु कश्चन भेदः अस्ति, किञ्चित् जागरूकतया अस्माभिः अवगन्तव्यम्। अग्रिमं पृष्ठं 64,100तमं पृष्ठं परिशीलयामः। प्रथमं वाक्यमस्ति अतीव विशिष्टम्। अहं त्वां प्रीणामि इति वाक्यमस्ति। अनुरागवान् कश्चित्, अनुरागवती काचित् वा अनुरागपात्रं जनम् उद्दिश्य एतद् वाक्यं वदति। सरलतया वक्तव्यं चेत् ऐ लव् यू इति आङ्ग्लभाषायां प्रसिद्धं यद्वाक्यमस्ति, तद्वाक्यं संस्कृतेन कथं वक्तव्यं, तस्मिन् प्रसंगे एतद्वाक्यम् उच्यते सामान्यतः, अहं त्वां प्रीणामि इति। किन्तु एषः प्रयोगः न तथा युज्यते इति ग्रन्थकारः वदति। सः लिखति, अत्र अहं त्वयि अनुरक्तः, अनुरक्ता अस्मि इति वा कथनं युज्यते, न तु अहं त्वां प्रीणामि इति। किमर्थम् इति चेत् प्रीणाति इत्यत्र प्रीण्य धातुः, सः नवमगणीयः। दशमगणीयः अपि कश्चन प्रीण्य धातुः अस्ति। दशमगणीयस्य रूपं तु प्रीणयति इति रूपं भवति। उभयोः अपि अर्थः समानः। कः अर्थः इति चेत् तर्पणं, सन्तोषजननं च इति। तस्मात् प्रीणाति प्रीणयति, अनयोः अर्थः सन्तोषं जनयति तर्पयति इति वा। सन्तोषजननादिकं
अनुरागस्य अनन्तरं भवति। प्रथमं तु अनुरागः भवेत्, तदनन्तरं सन्तोषजननं भवति। अनुरागप्रकटनदशायां न, अनुरागप्रकटनदशायामपि सन्तोषः तु जायते एव, तथापि तत्र अनुरागस्यैव प्राधान्यं, सन्तोषजननस्य तावत् प्राधान्यं न, अनुरागप्रकटनस्य एव अनुरागस्य एव प्राधान्यम् अधिकम्। अतः तत्र अनुरक्तोऽस्मि इति, स्त्री चेत् अनुरक्तास्मि इति वा प्रयोक्तव्यम्। त्वां प्रीणामि इति प्रयोगः न उचितः। त्वयि अनुरक्तः अस्मि इति पुरुषः वक्तुमर्हति, स्त्री चेत् त्वयि अनुरक्ता अस्मि इति वक्तुमर्हति। यदि अखण्डक्रियापदस्य प्रयोगे एव इच्छा तर्हि अनुरज्ये, अनुरज्यामि, अनुरजे, अनुरजामि इत्यादीनि रूपाणि प्रयोक्तव्यानि। रागार्थकः रञ्जधातुः, रञ्जरागे इति यः धातुः अस्ति सः चतुर्थगणीयः, प्रथमगणीयश्चापि, उभौ अपि तौ अकर्मकौ, उभयपदिनौ च, तस्मात् त्वाम् अनुरजे, त्वाम् अनुरज्ये इत्यादि वक्तुं न शक्यते। तस्मात् त्वयि इति सप्तम्यन्तं प्रयोक्तव्यं, न तु त्वाम् इति द्वितीयान्तम्। द्वितीयायां प्रयुक्तायां सकर्मकत्वं सिद्धं भवति। अकर्मकः धातुः अस्ति, कथं तथा प्रयोक्तुं शक्यते? अतः क्लेशः भवति। यत्र सन्तोषजननमात्रम् इष्यते तत्र प्रीणातेः, प्रीणयतेः वा प्रयोगः भवितुम् अर्हति। यः प्रीणयेत् सुचरितैः पितरं स पुत्रः इति प्रसिद्धः प्रयोगः अस्ति एव। प्रीणयति, प्रीणयेत्, पितरं प्रीणयेत् नाम पितुः सन्तोषं यः जनयेत् सः एव योग्यः पुत्रः। पुनः प्रीणयामो वासुदेवं प्रसिद्धं गीतमस्ति। इत्यादयः प्रयोगाः एतमेव अंशं समर्थयन्ति। अतः प्रीणाति शब्दः सकर्मकः इति तु सत्यं, किन्तु प्रीणाति, अहं प्रीणामि इत्युक्ते सन्तोषं जनयामि इत्यर्थः सिद्धः भवति तावदेव। अनुरक्तः अस्मि इति अर्थः सिद्धः न भवति। अतः अहं त्वाम् अनुरज्ये, अनुरज्ये इत्यपि वक्तुं न शक्यते इत्युक्तं। किमर्थमिति चेत् सः धातुः अपि अकर्मकः इति। अतः वाक्यविन्यासः एव अन्यप्रकारेण करणीयः भवति इति निश्चयः अभवत्। अहं त्वयि अनुरक्तः, अहं त्वयि अनुरक्ता इत्येवं प्रयोगः करणीयः अभवत्। तथापि त्वाम् इति कर्मपदं वक्तव्यम्, एषः अर्थः वक्तव्यः। कथं वक्तव्यः इति चेत् अन्यप्रकारेण चिन्तनं करणीयम्। अन्यः एव धातुः प्रयोक्तव्यः। अहं त्वां कामये इति प्रयोक्तुं शक्यते। वाल्मीकिरामायणे एषः प्रयोगः अस्ति। रावणः सीतामुद्दिश्य प्रेमनिवेदनं यदा करोति, कामये त्वां विशालाक्षी इति वाक्यस्य प्रयोगं कृतवान् अस्ति। अतः सरलः मार्गः अस्ति, अहं त्वां कामये इति प्रयोक्तुं शक्यते इति अन्यः मार्गः भवतु नाम। अग्रिमं वाक्यमस्ति, एवम् आशासमानः सः राजसमीपम् अगच्छत्।
एवम् आशासमानः राजसमीपम् अगच्छत्। आशासमानः इति अपशब्दः। आशासानः इति प्रयोक्तव्यम्। इच्छार्थकः शासधातुः अत्र शासु इच्छायां। सः आत्मनेपदी। प्रायः अयं नित्यम् आङ् पूर्वः। आङ् उपसर्गः पूर्वं भवति एव प्रायः। वर्तमाने प्रथमैकवचने आशास्ते इति रूपम्। उत्तमपुरुषस्य बहुवचनरूपं वयं सर्वेपि प्रयुञ्ज्महे एव। वयम् आशास्महे इति वदामः। आशास्ते इति रूपं शासु अनुशिष्टौ इति एषः धातुः तु परस्मैपदी शास्ति इति रूपं भवति। अनुशिष्टिः नाम नियोगः। शासु धातोः आत्मनेपदित्वात् शानचि आशासानः इति रूपम्। शास धातुः तस्य शानच् प्रत्ययः तदा आङ् इति उपसर्गोऽपि अस्ति। आशानः आशासानः इति रूपं भवति। धातोः अदन्ताङ्गत्वाभावात् मुक् विधायकस्य आने मुक् इति सूत्रस्य अत्र अप्रवृत्तिः। बहुत्र इदानीं वर्तते वर्तमानः, तथैव लज्जते लज्जमानः, कंपते कंपमानः। शानच् प्रत्यये सति सर्वत्र मकारः श्रूयते। किमर्थं मकारः श्रूयते इति चेत् मुक् तत्र आगमः अस्ति, मुक् आगतम् अस्ति। अत्र किमर्थं मुक् न भवति इति चेत् अदन्त अङ्गत्व अभावात्। मुक् विधायकस्य आने मुक् इति सूत्रस्य अत्र प्रवृत्तिः न भवति। अतः मुक् रहितं रूपमेव भवति, मुगागमः न भवति। तस्मात् मुक् रहितम् आशासानः इत्येव रूपम्। आशासमानः इति वक्तुम् इष्टं, तत्र तु मुक् अस्ति, किन्तु मुक् सहितं रूपं न भवति। मुक् रहितं रूपमेव प्रयोक्तव्यम्। अग्रिमं पृष्ठं बृहद्धातुरूपावलीकारः इच्छार्थकः शासधातुः प्रथमगणीयः अपि अस्ति इति वदति। यदि तस्य प्रामाणिकत्वम् अङ्गीक्रियेत तर्हि आशासमानः इति मुगागमसहितं रूपं साधु स्यात्। किन्तु कौमुद्यां सिद्धान्तकौमुद्यां कृदन्तरूपमालादिषु ग्रन्थेषु वा तादृशः धातुः दर्शितः नास्ति। तस्मात् तस्य धातोः प्रामाणिकता चिन्त्या एव। अतः आशासमानः इति प्रयोगस्य परिहारः एव वरम् इति ग्रन्थकारस्य आशयः। अग्रिमं वाक्यम् अस्ति विमर्शकः ग्रन्थान् विमर्शयति। कश्चन ग्रन्थः प्रकाशितः भवति, सः ग्रन्थः कथम् अस्ति, तस्य गुणवत्ता कीदृशी अस्ति, निर्णयं कः करोति इति चेत् विमर्शकः करोति। विमर्शकाय ग्रन्थाः दत्ताः, विमर्शकः तान् ग्रन्थान् विमर्शयति इति वाक्यप्रयोगः अस्ति। विमर्शयति इति ण्यन्तं रूपम् अत्र प्रयुक्तमस्ति। एतद् ण्यन्तं रूपमस्ति अस्थाने। विमृशति इति अण्यन्तं रूपं प्रयोक्तव्यम्। विमृशति इति अण्यन्तं रूपं प्रयोक्तव्यम्।
आमर्शनार्थकः मृषधातुः षष्ठगणीयः तस्मात् विमृशति इति रूपं सिद्धं। विमृशति इति रूपम्। एषः धातुः प्रेरणार्थक निच् प्रत्यय रहितः विमृशति इति। अतः अन्यन्तः धातुः इति उच्यते। प्रेरणार्थके निचि विमर्शयति इति रूपम्। एतत् निच् सहितं विमर्शयति इति रूपं भवति, किन्तु तत् निच् सहितं रूपम्। अतः तद् ण्यन्तम्। क्वचित् अयं निच् स्वार्थे अपि क्रियते अगतिकगत्या। कुत्रचित् अन्या गतिर्नास्ति इति कारणतः स्वार्थे निच् इति अस्माभिः उच्यते। अत्र तु अन्यन्तरूपेण एव इष्टसिद्धिः। अतः ण्यन्तस्य न कापि आवश्यकता। ण्यन्तस्य आवश्यकता एव नास्ति। अन्यन्तः धातुः अस्ति, तेन एव इष्टसिद्धिः भवति। ण्यन्तरूपप्रयोगविषये आधिक्येन भ्रान्तिः दृश्यते लोके। यत्र इच्छा भवति तत्र सर्वत्र स्वार्थे ण्यन्तस्य प्रयोगः भवितुं न अर्हति। प्रयोगं तु कुर्मः, अनन्तरं स्वार्थे णिच् कृतमस्ति इति वदामः, किन्तु वस्तुतः तथा वक्तुं न शक्यते। यत्र यत्र इष्यते तत्र सर्वत्र स्वार्थे णिच् प्रयोगः कर्तुं न शक्यते। किन्तु ण्यन्तमोहः बहुत्र दृश्यते। ण्यन्तविषये मोहः वा अविवेकः वा, अज्ञानम् इति वक्तव्यं भवति, ज्ञानमेव नास्ति। कथमपि तादृशः प्रयोगः बहु दृश्यते। कानिचन उदाहरणानि यथा, इत्युक्ते अत्र सर्वत्र अन्यन्तरूपेण एव इष्टसिद्धिः अस्ति चेदपि ण्यन्तरूपस्य प्रयोगः क्रियते। तादृशानि कानिचित् उदाहरणानि सन्ति। यथा ण्यन्तरूपाणि सौचिकः वस्त्रं सीवयति इति वदामः। सौचिकः किं करोति? वस्त्रं सीवयति। किन्तु सीवयति इति निजन्तरूपस्य प्रयोगस्य आवश्यकता नास्ति। सौचिकः वस्त्रं सीव्यति इति कथनमेव पर्याप्तम्। वृथा सीवयति इति निजन्तस्य प्रयोगस्य आवश्यकता नास्ति। अग्रे तरुणः वस्त्रं धारयति। धारयति इति निजन्ते रूपमस्ति। पिता पुत्रेण वस्त्रं धारयति, तथा तरुणः वस्त्रं धरति, अणिजन्तं रूपम्। एतदेव पर्याप्तम्। बालकः चित्रम् अवलोकयति, एतद् निजन्तं रूपमस्ति। अणिजन्तं रूपं भवति अवलोकते। बालः चित्रम् अवलोकते, तावदेव। अवलोकयति इति नावश्यकमेव, अवलोकते। तथैव बालकः रुचिम् आस्वादयति। आस्वादयति निजन्तं रूपम् एतदस्ति। अणिजन्तं रूपं भवति आस्वदते। बालकः रुचिम् आस्वदते। रक्षकः गृहं रक्षयति। रक्षयति निजन्तं रूपमस्ति, नावश्यकम्। रक्षकः गृहं रक्षति, तावता एव इष्टसिद्धिः। अनन्तरं लेपकारः वर्णं किमपि सः लेपयति। लेपयति, लेपकारः लेपयति, एतद् निजन्तं रूपं, नावश्यकम्। अणिजन्तं रूपं भवति लिम्पति। लेपकारः लिम्पति। लिम्पति इति प्रयोगः प्रसिद्धः एव।
लिम्पति इव तमोऽङ्गानि इति अलङ्कारशास्त्रे अत्यन्तं प्रसिद्धमस्ति। भवतु नाम सः दुरभ्यासं विसर्जयति। विसर्जयति इति निजन्तं रूपं, तद्नावश्यकं। सः दुरभ्यासं विसृजति। विसृजति इति कथनं पर्याप्तम्, अणिजन्तं रूपं पर्याप्तं। तावता एव अपेक्षितः अर्थः सिद्धः भवति। अनन्तरं तत्र एका सूचना अस्ति, इदमत्र स्मर्तव्यं। लोकृभाषायां धातुः स्वदधातुः च दशमगणीयोऽपि अस्ति। तथापि अन्यन्तस्य धातोः सद्भावात् तस्य प्रयोगे क्लेशराहित्यं तस्य एव प्रयोगः वरम्। अग्रेपि अस्ति, अग्रिमपृष्ठे किञ्चित् अनुवर्तते। कर्मकरः जलं सेचयति। सेचयति इति निजन्तं रूपमस्ति। कर्मकरः जलं सिञ्चति, अणिजन्तं रूपम्, एतदेव पर्याप्तम्। अनन्तरं चिन्तकः आलोचयति। आलोचयति निजन्तं रूपम्, एतस्य प्रयोगस्य आवश्यकता नास्ति। चिन्तकः आलोचते। आलोचते, किन्तु आलोचते इत्युक्तं चेत् आत्मनेपदित्वेन प्रयोगः करणीयः। आलोचते इत्येव। आलोचयति इति निजन्तं कृत्वा परस्मैपदित्वेन प्रयोगं करोमि इति भवान् वदति चेत् तस्य आवश्यकता नास्ति इति वदामः। अन्तिमं वाक्यमस्ति, प्रकाशकः लेखं प्रकटयति। लेखं प्रकटयति। प्रकाशकः लेखं प्रकटति, तावदेव पर्याप्तं। प्रकटति इत्यस्यैव निजन्तं रूपं प्रकटयति। स्वयं यदा करोति प्रकटति इति पर्याप्तं। प्रकाशकः लेखं प्रकटति इति पर्याप्तम्। एवं बहुत्र ण्यन्तस्य आवश्यकता न भवति, तथापि वयं ण्यन्तस्य प्रयोगं कुर्मः। एतदेव ग्रन्थकारः वदति, ण्यन्तमोहः इति वदन् अस्ति। अग्रिमवाक्ये अस्ति, अयं ण्यन्तमोहः वर्तमाने एव न भूतकृदन्तप्रयोगस्थले अपि आधिक्येन दृश्यते। तन्नाम अन्यन्तेन एव इष्टसिद्धौ ण्यन्तप्रयोगः क्रियते। महता श्रमेण ण्यन्तस्य समर्थनं शक्येत। स्वार्थे एव णिच् कृतमस्ति इति उक्त्वा कथमपि समर्थनं कर्तुं शक्येत, किन्तु किं व्यर्थपरिश्रमेण। अन्यन्तस्यैव रूपस्य प्रयोगः वरम्। तद् यथा एवं प्रयोगः मास्तु, एवं प्रयोगः भवतु इति स्तम्भद्वयं कृत्वा ग्रन्थकारः दर्शितवान् अस्ति। शिरोवेदना वर्धिता। शिरोवेदना वृद्धा। वृद्धा इति कथनेन कदाचित् भ्रमः भवति इति संशयः अस्ति चेत् तदर्थं प्र इति उपसर्गः योजितः अस्ति। शिरोवेदना प्रवृद्धा। वृद्धा इति कथनेन कदाचित् स्थविरायाः स्मरणं भवेत् इति कारणतः उपसर्गमपि योजयित्वा शिरोवेदना प्रवृद्धा इति प्रयोगः कृतः अस्ति। एवमेव प्रयोगकरणं वरम्। क्षीरं दूषितं न क्षीरं दुष्टं। दूषितम् इति सिद्ध्यति, किन्तु प्रेरणार्थे अन्यः कश्चन तत्र गत्वा किमपि पातितवान्, तेन क्षीरं दूषितं भवितुम् अर्हति। क्षीरं स्वयं तु दुष्टम्। सः चोरं बन्धितवान्, नावश्यकं निजन्तस्य प्रयोगः। सः चोरं बद्धवान्। अधिकारिणा एवं निर्देशितं। निर्देशितं निजन्तस्य प्रयोगः अस्ति, नावश्यकः। अधिकारिणा एवं निर्दिष्टम्।
क्तप्रत्ययः निर्दिष्टम् अणिजन्तरूपं पर्याप्तम्। जनाः यानं नोदितवन्तः, नोदितवन्तः निजन्तस्य प्रयोगः कृतः अस्ति, नावश्यकः। जनाः यानं नुन्नवन्तः अथवा नुत्तवन्तः रूपद्वयं भवति। भक्ताः रथम् आकर्षितवन्तः। प्रायः वयं सर्वेपि एतं दोषं कुर्मः, आकर्षितवान् आकर्षितवान् इति वदामः। भक्ताः रथम् आकर्षितवन्तः, भक्ताः रथम् आकृष्टवन्तः अणिजन्तं रूपं, तेनैव इष्टसिद्धिः। रथम् आकृष्टवन्तः। कृष्णः सर्वेषां मनः आकर्षितवान् इति न वक्तव्यम्, सर्वेषां मनः आकृष्टवान् इति वक्तव्यम्। शत्रवः नगरम् आक्रमितवन्तः निजन्तं रूपमस्ति। न शत्रवः नगरम् आक्रान्तवन्तः। कृषिकः वृक्षं छेदितवान्, निजन्तं रूपं नावश्यकं। कृषिकः वृक्षं छिन्नवान्। गुरुः मन्त्रम् उपदेशितवान्, उपदेशितवान् नावश्यकं। गुरुः मन्त्रम् उपदिष्टवान्, उपदिष्टवान् अणिजन्तं रूपम्। शुनकः दंशितवान् नावश्यकं। शुनकः दष्टवान्। विमर्शकः विमर्शितवान्, विमर्शकः विमृष्टवान्। सा लतां सिंचितवती, सा लतां सिक्तवती। सभा विसर्जिता, सभा विसृष्टा। अभिमन्युः व्यूहं भेदितवान्, अभिमन्युः व्यूहं भिन्नवान्। सः सर्वत्र भ्रमितवान्, सः सर्वत्र भ्रान्तवान्। तो एतेषु सर्वेषु वाक्येषु यत्र वस्तुतः निजन्तरूपस्य प्रयोगस्य आवश्यकता नासीत्, अणिजन्तस्य प्रयोगेणैव इष्टसिद्धिः, तथापि निजन्तमोहात् निजन्तरूपं प्रयुक्तवन्तः सन्ति प्रयोक्तारः। अस्माभिः तस्य परिहारः करणीयः। एकं वाक्यमस्ति अग्रिमपृष्ठे। यदि नुन्नवान्, छिन्नवान्, भिन्नवान् इत्यादयः क्लेशाय इति भाव्यते, तर्हि नोदनं कृतवान्, छेदनं कृतवान्, भेदनं कृतवान् इत्येवं सरलः प्रयोगः क्रियताम् इति सरलः मार्गः अपि दर्शितः अस्ति। एतावता अद्यतनं पाठं समापयामि। नमो नमः।